प्रणामः। अस्मिन् चित्रमुद्रणे वयं वृक्षाङ्गसूत्राध्यायं पठामः, यत्र प्रमुखतया पत्रविषये विवरणं कृतमस्ति। प्रथमं प्रार्थना। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय वृक्षराजाय ते नमः। वृक्ष वल्ली गुल्मानांच अंगैः साधर्म्यं वैधर्म्यं तुल्यातुल्य प्रकृतिं समीक्ष्य गणविभागं पश्यामः। अत्र आदौ पत्रम् अधिकृत्य गणाधिकारं पठामः। पत्राणि तु वायुः आतप वर्णानि अभिगृह्णन्ति। प्रथमं पत्रस्य पर्यायपदानि कानि? ते पत्रं, पर्णं, पक्षं, दलं, पलाशं, छदः, बर्हं च इति। नवपत्रं अथवा नूतनपत्रं तु प्रवालः नो चेत् किशलयः इति स्मरामः। शिशिरे ये च पादपाः जीर्णपत्रवर्जिताः भवन्ति तेषां माधवे पुनः नूतनपल्लवानि समुद्भवन्ति। मधुमासे ये पत्रं सञ्जयति तं मधुपर्णम् इति अभिधीयते। पत्राङ्गाणि कानि? ते वृन्तं, पत्रशिरा, पत्रपक्षं, माठिः, पट्टिकम् इत्यादयः भवन्ति। एकैकस्य विवरणं पठामः। पत्रबन्धनं तु शिराणां संसक्तेन वृन्ते यत् पत्रसंयोगं तदेव पत्रबन्धनं। तच्च द्विविधं भवति, पृष्ठग्रन्थिकं प्रान्तग्रन्थिकं च। पृष्ठग्रन्थिकबन्धनं तु पत्रपृष्ठे यत् वृन्तसंयोगं भवति तदेव पृष्ठग्रन्थिकम् इति। प्रान्तग्रन्थिकबन्धनं तु पत्रपर्यन्ते यत् वृन्तसंयोगं भवति तदेव प्रान्तग्रन्थिकम्। एवं पत्रबन्धनं तु द्विविधं भवति। इदानीं पत्रपक्षं नाम किम्? पत्रपक्षं तु वृन्तात् ऊर्ध्वम् उभयतः यदङ्गं भवति तदेव पत्रपक्षम्। अनन्तरं वृन्तं पत्रस्य, पुष्पस्य, फलस्य अपि धारकं भवति। कस्यचित् पत्रवृन्तम् उभयतः पक्षसङ्काशमङ्गं दृश्यते, तदेव वृन्तपक्षम् इति जानीमः वयम्। इदानीं वृन्तबन्धनम्। वृक्षशाखासु वृन्तबन्धनं तु सप्तविधं भवति। सङ्कुलबन्धनं, द्वितीयः अस्ति पङ्क्तिबन्धनं, पक्षपङ्क्तिबन्धनं, व्यत्यासपक्षपङ्क्तिबन्धनम्, अराबन्धनं, पुङ्खबन्धनम्, अन्तिममस्ति कूर्चबन्धनम् इति। प्रथमं सङ्कुलबन्धनम्। सङ्कुलबन्धनं तु शाखासु वृन्तसंयोग्यं वैषम्येन भवति तदेव सङ्कुलबन्धनम्। यत्र उभयपार्श्वे शाखानां वृन्तेन श्रेण्या यत् वृन्तबन्धनं दृश्यते तदेव पङ्क्तिबन्धनम् इति जानीमः। तृतीयः अस्ति पक्षपङ्क्तिबन्धनम्। पक्षपङ्क्तिबन्धने पर्णानि शाखायाः उभयतः श्रेण्या बन्धयन्ति। व्यत्यासपक्षपङ्क्तिबन्धनं नाम किम्? व्यत्यासपक्षपङ्क्तिबन्धने पर्णानि शाखायाः उभयतः व्यत्यासेन यत् उपर्युपरि बन्धनं दृश्यते तत्र व्यत्यासपक्षपङ्क्तिबन्धनम् इति वयं जानीमः। पुङ्खबन्धनम्। युषुपुङ्खाकारेण समपक्षपङ्क्तिकेन माढिनी यत् वृन्तबन्धनं भवति तदेव पुङ्खबन्धनम्। अराबन्धनं तु
चक्रस्य अरका इव शाखासु वृत्तमण्डलेन यदेव वृन्तसंयोगं तदेव अराबन्धनमिति। इदानीं कुर्चबन्धनं किम्? कुर्चबन्धनञ्च कुर्च इव संस्थानं वृक्षशीर्षे यत् बन्धनम् अथवा वृक्षस्य उपरि कुर्च इव दृश्यते चेत् कुर्चबन्धनम् इति स्मरामः। यथा ताळ नारिकेल क्रमुक खर्जूरेषु तृणजातिषु वृक्षेषु एवं दृश्यते खलु, तदेव कुर्चबन्धनम्। एवमेव वृन्तबन्धनं सप्तविधं भवति। इदानीं कस्मिंश्चित् वृक्षे वृन्तहीनं पत्रं दृश्यते, तच्च काण्डे संवीतं भवति। एतदेव काण्डाक्रान्तपत्रम् इति स्मरामः। पत्रशिरा तु पत्रे रेखाङ्कितेन रसवः च भवति। पत्रे शिराणां सन्निवेशो द्विविधो भवति, प्रगुणं वेलितं च। प्रगुणं ऋजुक्रमेण यत् संस्थानं तदेव प्रगुणमिति जानीमः। वेलितं तु वक्रेण वा जालवत् यत् संस्थानं भवति तदेव वेलितम्। प्रगुणस्य मौञ्जपत्रं वेलितस्य जालिकपत्रम् इति अन्यनामानि सन्ति। धन्यवादः।